అందరికీ ప్రకృతి ప్రిపేర్ ఛానల్కి స్వాగతం. శ్రీ సూక్తం. ఓం हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह. तां ममावह जातवेदो लक्ष्मीमनपगामिनीं. यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्. अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं. श्रियं देवीमुपाह्यये श्रीर्मा देवी जुषतम्. कां सोष्मितां हिरण्यप्राकारामार्धज्वलन्ती नृपान्तर्पर्तयन्तीं पद्मे स्थिता पद्मवर्णां तामिहोपाह्यये श्रियम्. चन्द्रार्पवासं यशसा ज्वलन्ती श्रियं लोकदेवजुष्टामुदाराम्. तान् पद्मिनीं शरणमह प्रपद्ये लक्ष्मीर्मेनस्य तां श्रवणे. आदित्यवर्णोतपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः. तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्यलक्ष्मीम्. उपैतु मां देवसखः कीर्तिश्च मणिना सह. प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिर्कीर्तिं वृद्धिं ददातु मे. क्षुत्पिपासामालाञ्ज्येष्ठमलक्ष्मीर्नाशयाम्यहम्. आभूतिमनं वृद्धिं च सर्वां निर्गुदमे गृहत्. गन्धद्वारां दुरादर्शं नित्यपुष्टागिरीशिनीम्. ईश्वरीगं सर्वभूतानां तमिहोपाह्यये श्रियम्. मनसः काममाकूतिं वाचः सत्यमसीमहि. पशूनां रूपमन्नस्य श्रीस्वयूदतां यशः. कर्दमेन प्रजाभूत मयि सम्भव कर्दमा. श्रियं वासय मे कुले मातरं पद्ममालिनीम्. आपश्रुजन्तु स्निग्धानि चिक्लीतवसमे गृहे. निच देवी मातरं श्रियं वासय मे कुले. आर्दत् पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम्. चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो ममावह. आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीम्. सूर्यां हिरण्मयीं लक्ष्मी जातवेदो ममावह. तां ममावह जातवेदो लक्ष्मीमनपगामिनीम्. यस्यां हिरण्यं प्रभूतार्गिवो दास्योऽस्वान् विन्देयं मम पुरुषानहम्. ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्. श्रीवर्चस्यमायुष्यमारोग्यमाविदात् पवमानां महीयते. धनं धान्यं पशुं बहु पुत्रलाभं शतसंवत्सरः दीर्घमायुः. य एवं वेद. ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्. ॐ शान्ति शान्ति शान्तिः.